तो कृतपूर्वी कटम इत्यत्र कृत शब्दः विद्यते, पूर्व शब्दः विद्यते, अथ च इनि प्रत्ययः विद्यते। कृत इत्यत्र क्री धातुः विद्यते, अक्ता प्रत्ययश्च विद्यते। एवं रीत्या कृत पूर्वी इत्यनेन शब्देन तद्धितान्त सहयोगेनैव पूर्वकालिक क्रियायाः उपस्थितिः भवति। कृत मात्र सहयोगेन पूर्वकालिक क्रियायाः उपस्थितिः न भवति। कृतिग्रहण सामर्थ्यात् यत्र कृत मात्र सहयोगेन क्रियायाः उपस्थितिः भवति तत्रैव तद्क्रिया निरूपित कर्तृत्वे कर्मत्वे च षष्ठी विभक्तिः। प्रकृते कृतपूर्वी इत्यत्र या तद्धित वृत्तिः जाता तया तद्धित वृत्त्या सहयोगे नैव अर्थोपस्थितिः पूर्वकालिक क्रियायाः उपस्थितिः। अतः यत्र तद्धित वृत्ति सहयोगेन क्रियायाः उपस्थितिः भवति तद्क्रिया निरूपित कर्तृत्वे कर्मत्वे च षष्ठी विभक्तिः मा भूत्। एतदर्थम एव सूत्रे कृतिग्रहणं कृतम्। एवं सति कृतपूर्वी कटम इत्यत्र कट शब्दात् षष्ठी विभक्तिः नैव भवति। यतो हि अत्र क्री धात्वर्थ क्रिया निरूपितं यद्यपि कर्मत्वं कट शब्दे विद्यते किंतु क्री अत्र हि क्री धातुना स्वातंत्रेण क्रियायाः उपस्थितिः न जायते। कृत इत्यनेन कृत मात्र सहयोगेन क्रियायाः उपस्थितिः न जायते किंतु तद्धित प्रत्यय सहयोगे नैव पूर्वकालिक क्रियायाः उपस्थितिः अतो अत्र षष्ठी विभक्तिः न भवति। इदमेव तात्पर्यं विद्यते कृतपूर्वी कटम इत्यस्य। अग्रिमं सूत्रमस्ति उभय प्राप्तौ कर्मणि। उभय प्राप्तौ कर्मणि इत्यत्र इत्यस्मिन् सूत्रे द्वे पदे स्तः। एकं पदमस्ति उभय प्राप्तौ, एकंच पदमस्ति कर्मणीति। तो कर्मणीति सप्तम्यन्तं अत्र च या सप्तमी तस्याः सप्तम्याः विषयत्वम् अर्थः अर्थात कर्मत्वम् उद्दिश्य कर्मणि कर्मत्वम् उद्दिश्य षष्ठी विधीयते। कुत्र तो उभय प्राप्तौ। उभय प्राप्तौ इत्यस्मिन् शब्दे बहुव्रीहि समासः। उभयोः प्राप्तिः यस्मिन् कृति सः उभय प्राप्तिः सो अयम् उभय प्राप्तिः। तत्र बहुव्रीहि समासः तत्रैव भवति यत्र अन्य पदार्थस्य प्रसिद्धिः। यदि अन्य पदार्थस्य प्रसिद्धिः न भवति अथवा ययोः पदयोः येषां पदानां वा बहुव्रीहि समासः क्रियते तेनैव तेषां या तैः पदैः एव यदि अन्य पदार्थस्य अंतर्भावः भवति चेत् बहुव्रीहि समासः नैव जायते। अतः अत्र उभय प्राप्तौ इत्यत्र बहुव्रीहि समासः यतः विद्यते अतः अन्य पदार्थ सिद्धये पूर्व सूत्रात् कर्तृकर्मणोः कृति इत्यस्मात् सूत्रात् कृतिपदम् अनुवर्तते। सप्तम्यन्तं कृति इति पदस्य अनुवृत्तिः। एवं रीत्या भवति समासः उभयोः प्राप्तिः यस्मिन् कृति सो अयम् उभय प्राप्तिः। तो उभय प्राप्तिः अर्थात कृदंत संयोगेन उपस्थापिता या क्रिया तया तद क्रिया निरूपितं यत्र कर्तृत्वं कर्मत्वं च उभयं विद्य कर्तृवाचकं पदं कर्मवाचकं च पदं वाक्ये उभयं विद्यते तदा कर्मवाचकं यत् पदं तत् कर्मवाचकात् पदाद् एव षष्ठी विभक्तिः भवति। यथा उदाहरणं दत्तं आश्चर्यः। तो आश्चर्यः इति विस्मय रूपार्थ बोधकत्वेन आश्चर्य शब्दः उपात्तः। तत्र कारणं किमस्ति यत् कार्यं
यह जनः करोति सः जनः एव यदि तद कार्यं करोति तदा न भवति कश्चनपि विस्मयः। किंतु यत् कार्यं यः जनः न करोति तत् कार्यमपि यदि कदाचित् सः जनः करोति चेत तदा विस्मयः भवति। यथा अन्यस्य योग्यम अन्यत् करोति, अर्थात लवण रूपात्मकं कार्यं लवण रूपात्मकं यत् कार्यं तत् कार्यकरणे अस्ति कश्चन समर्थः और कश्चित् च नास्ति समर्थः। यह लवण रूपात्मके कार्ये कर्तव्ये या लवण रूपात्मकं यद् कार्यं तद् कार्यकरणे यह समर्थः नास्ति सः अपि यदि लवणं करोति तदा विस्मयस्य कारणं तदा भवति विस्मयः। तो अतः अत्र विस्मय रूपार्थ बोधनाय एव आश्चर्यः इति पदम् उपात्तं। वस्तुतः तत्र षष्ठी अथवा तद्भिन्नस्य विभक्तेः न काचित् विभक्तिदुपादने न काचित् भूमिका वर्तते, मात्र विस्मय रूपार्थ बोधनाय एव आश्चर्य इति पदं विद्यते। वाक्यप्रयोगः अस्ति यद् अगोपेन गवां दोहः इत्येव वाक्यप्रयोगम्। अगोपेन गवां दोहः विचारयन्तु। अत्र अगोप इति पदं दत्तं वाक्ये। तो यह गोपः अस्ति तत्तु दोहनं करोति एव। यह गोपः अस्ति सः तु दोहनक्रिया करोति एव, किंतु यह गोपः नास्ति सः अपि यदि दोहनक्रिया उत्पाद्यते दोहनक्रियां करोति तदा विस्मयः। इदमेव कारणं विस्मयस्य। अतएव विस्मय बोधयितुमेव अगोप इति पदं दत्तं। यतोहि यः गोपः तस्य तु दोहनक्रिया स्वाभाविकं कार्यम् अस्ति, किन्तु यः गोपः नास्ति तस्य गोपस्य अगोपस्य दोहनक्रिया स्वाभाविकं कार्यं नास्ति। तो यदा अस्वाभाविकं कार्यं करोति चेत् विस्मयः भवतु। अगोपः अगोपेन गवां दोहः। अत्र दुह धातुः अर्थः अन्तः द्रवद्रव्य स्थित विभागानुकूलो व्यापारः एव। अथ च दुह धातोः यदा घञ् प्रत्ययः क्रियते तदा दोहः इति क्रियावाचकः शब्दः निष्पद्यते। दुह धातोः अत्र घञ् प्रत्ययः भावे रूपे अर्थे विद्यते। दुह धातोः अत्र घञ् प्रत्ययः भावे रूपे अर्थे विद्यते। अब भावार्थकः ये प्रत्ययः भवन्ति ते प्रकृत्यर्थस्य अनुवादकाः एव भवन्ति। भावार्थक प्रत्ययानां प्रकृत्यर्थात् रिक्तः अर्थः नैव भवति। एवञ्च दुह धातोः यदा घञ् प्रत्ययः जातः दुह धातोः यदा घञ् प्रत्ययः भवति भावार्थे तदा दुह इत्यस्य यः अर्थः सः एव अर्थः विद्यते दोह इति शब्दस्य। तो दुह धातोः अर्थः अस्ति अन्तः द्रवद्रव्य स्थित विभागानुकूलो व्यापारः। तो अन्तः द्रवद्रव्य स्थित विभागानुकूल व्यापारार्थकः यः प्रकृत्यर्थः सः एव अर्थः दोह इत्यत्र प्रकृति प्रत्यय विशिष्ट समुदायस्यापि। एवं च दुह धातु अन्तः द्रवद्रव्य स्थित विभागानुकूलो यः व्यापारः तस्य व्यापारस्य आश्रयः कः विद्यते अगोपः इति। अतः दुह धात्वर्थ व्यापाराश्रयत्वेन अगोप पदस्य कर्तृसंज्ञा। अथ च दुह धातोः यत् फलं विद्यते तस्य फलस्य आश्रयः गो इति।
कथम तो मया किम उक्तम दुह धातोः अर्थः अंतः द्रव द्रव्य स्थित विभागानुकूलो व्यापारः। तो यदा अंतः द्रव द्रव्य स्थित विभागानुकूलो व्यापारः तदा व्यापारजन्यं फलं विद्यते किमिति व्यापारजन्यं फलं विद्यते विभाग इति। तस्य विभागस्य आश्रयः कः विद्यते तो आश्रयः विद्यते गो इति। अतः दुह धात्वर्थ व्यापाराश्रयत्वेन अगोपपदस्य कर्तृसंज्ञा दुह धात्वर्थ व्यापारजन्य फलाश्रयत्वेन गोपदस्य कर्म संज्ञा एवंच उभयत्र अत्र षष्ठी विभक्ति प्राप्ता ताम प्राप्ताम षष्ठी विभक्तिं नियमयति अनेन सूत्रेण यद यत्र उभयोः प्राप्तिः अस्ति अर्थात कर्तृवाचकात् पदात् कर्मवाचकात् च पदात् यत्र एक कालावच्छेदेन षष्ठी विभक्तेः प्राप्तिः तत्र कर्मणि एव षष्ठी भवति न तु कर्तरि। अतः कर्मवाचकं यत् पदं विद्यते गो इति पदं तस्मात् गोपदादेवत्र षष्ठी विभक्तिः अथ च अगोप यत् कर्तृवाचकं पदं तस्य अनुक्तत्वात् अनुक्ते कर्तरि तृतीया इति रीत्या अगोपेन गवां दोहः इति प्रयोगः इति वाक्य प्रयोगः साधुतां भजति इति। अग्रिमं वार्तिकमस्ति अस्ति स्त्री प्रत्ययोः अककारयोः नायम नियमः। अयम नियमः कः नियमः नियमः अर्थात उभय प्राप्तौ कर्मणीति नियमः। उभय प्राप्तौ कर्मणीति अनेन कः नियमः जातः तो अनेन सूत्रेण अयमेव नियमः जातः यद यत्र एक कालावच्छेदेन यद् धात्वर्थ क्रिया निरूपितं कर्तृत्वं कर्मत्वं च विद्यते तत्र उभयोः पदयोः उभाभ्यां पदाभ्यां षष्ठी विभक्ति प्राप्ता भवति तत्र कर्मण्येव षष्ठी। किंतु अयम नियमः यत्र अक अकारयोः अक प्रत्ययः अथ च अकार प्रत्ययः स्त्रीत्वरूपार्थ बोधकः विद्यते तत्र अयम नियमः न भवति। अर्थात तदस्थले कर्तरि कर्मणि च एक कालावच्छेदेन षष्ठी विभक्तिः जायते। यथा उदाहरणं दत्तं यद रुद्रस्य जगतः भेदिका विभित्सा वा। तो रुद्रस्य जगतः भेदिका अत्र भिद धातोः णबुच् प्रत्ययः णबुल प्रत्ययः नास्ति भिद धातोः णबुच् प्रत्ययः विद्यते। णबुच् प्रत्यय कृते सति बु इति अवशिष्यते तस्य अकादेशः भेदक इति भवति। स्त्रीत्व विवक्षायां अट्राप प्रत्यस्थात्कात् पूर्वस्य इदाप्यसुपाहित्यनेन सूत्रेण इत्वे कृते सति भेदिका इति शब्दः सिद्ध्यति। अत्र हि भिद धातोः भेदनानुकूल व्यापारः अथवा भिदिर् विदारणे विदारणानुकूल व्यापारः विद्यते। किंतु कृदंत मात्र शक्ति सहयोगेन जायमाना या उपस्थिता या क्रिया तद क्रिया निरूपितं कर्तृत्वं कर्मत्वं च कुत्र विद्यते तो कर्तृत्वं विद्यते रुद्रपदे कर्मत्वं च विद्यते जगत्पदे। अतः अत्रापि कर्तृवाचकस्य शब्दस्य अथ च कर्मवाचकस्य शब्दस्य वाक्ये अस्मिन् प्रयोगात् एक कालावच्छेदेन उभयोः प्राप्तिः विद्यते। किंतु उभय प्राप्तौ कर्मणीति नियमस्य अत्र प्रवृत्तिर् न दृश्यते। नियमस्य प्रवृत्तिर् न भवति वार्तिकेन निषेधात् यद् अक अकारयोः स्त्री प्रत्ययोः अक अकारयोः। तो अत्र स्त्री प्रत्ययः अक इति विद्यते। अक अणबुचित्यनेन अणबुचित्यानन्तरं टा प्रत्ययः जातः। अतः अकारान्तः अक इति अंत अक इति अंतभूतः शब्दः विद्यते। अत्र अतो अत्र
उभय प्राप्तौ कर्मणीति नियमस्य प्रवृत्तिः न भवति। एवं रीत्या उभयत्र षष्ठी अर्थात कर्मणि षष्ठी अथ च कर्तरि षष्ठी। एवमेव विभित्सा विभित्सा इति शब्दः दत्ता, कुत्रचित् चिकित्सा इति शब्दः दत्ता, चिकीर्षा इति शब्दः दत्ता। भवतु नाम अत्र विभित्सा भेत्तुम इच्छा विभित्सा। तो भेत्तुम इच्छा विभित्सा इत्यत्र भिद धातोः सन प्रत्यय कृते सति विभित्स इति शब्दः जाता। विभित्स इति शब्दात् एकं सूत्रम् अस्ति अप्रत्ययात्। तो विभित्स इति शब्दात् अप्रत्ययात् इत्यस्मात् सूत्रात् अप्रत्ययः विभित्स अप्रत्ययान्तानां स्त्रीत्वं भवति, अतः टाप कृते सति विभित्सा। तो अत्र विभित्सा इत्यत्र धातुः विद्यते विभित्स इति। विभित्स धातोः सन प्रत्ययः इच्छा। अत्र कश्चन अस्ति नूतनः विषयः, सः विषयः अवश्यमेव श्रोतव्यः। अन्यत्र कथयामि, यथा कर्तुम् इच्छति चिकीर्षति, कर्तुम् इच्छति चिकीर्षति। चिकीर्षति इत्यत्र क्री धातोः सन प्रत्यय कृते सति चिकीर्ष इति भवति। अनन्तरं लट् सप् इत्यादि कृते चिकीर्षति इति भवति, किन्तु भवतु नाम चिकीर्ष शब्दे। अत्र विचारणीयः विद्यते यद् क्री धातोः अर्थः अस्ति उत्पत्ति अनुकूलो व्यापारः, सन प्रत्ययस्य अर्थः विद्यते इच्छा। सन प्रत्ययार्थः यः इच्छा, सा इच्छा कस्य तया इच्छया कस्य विवक्षा भवति? फलस्य अथवा व्यापारस्य अथवा फलव्यापारयोः उभयोः। अतः इति विचारणायाम् अत्र धात्वर्थ विशेषभूतः यः व्यापारः तद् व्यापार विषयिणी एव इच्छा विवक्षते, न तो फल विषयिणी इच्छा। अतः चिकीर्षा इत्यस्मिन् स्थले देवदत्तः चिकीर्षति अथवा देवदत्तस्य ग्रामस्य चिकीर्षा इत्यादि स्थले यः व्यापारः विद्यते क्री धातु उत्पत्ति अनुकूलो व्यापारः तद व्यापार विषयिणी इच्छा, सा च व्यापार विषयिणी इच्छा देवदत्ते विद्यते। और उत्पत्ति अनुकूल रूपम यत फलम तद फलस्य आश्रयः विद्यते कः? ग्रामिति। प्रकृते किमस्ति? भिद धातुः। भिद धातोः सन प्रत्यय कृते सति विभित्स इति भवति। अत्रापि भिद धातोः भिदिर् विदारणे यदा धातुः स्वीक्रियते तदा विदारणानुकूलो व्यापारः। तो सन प्रत्ययस्य अत्र सन प्रत्ययस्य प्रकृतिरस्ति भिद। भिद धातुजन्यः अर्थः विदारणानुकूलो व्यापारः। विदारणानुकूल व्यापारयोः मध्ये अर्थात फल व्यापारयोः मध्ये किं विषयिणी इच्छा, ईदृशी इच्छा या किं विषयिणी इच्छा गृह्यते तदा अत्रापि व्यापार विषयिणी एव इच्छा स्वीकरणीया। तो अत्र यः व्यापाराश्रयः विद्यते रुद्र इति। अतः रुद्रस्य यदा इच्छा भवति यदहं जगतः उपसंहारं करवाणि तदा सः जगतः उपसंहारं करोति। अतः विदारणानुकूल यः व्यापारः तद व्यापार विषयिणी इच्छा विद्यते कुत्र? रुद्रपदे। अतः रुद्रपदं कर्तृवाचकम् एवंच जगत्पदं कर्मवाचकम्। एवं रीत्या उभयत्र कर्तृकर्मणोः षष्ठी विभक्तेः प्राप्ता भवति। किन्तु वार्तिकेन निषेधा, किन्तु उभय प्राप्तौ कर्मणि इत्यनेन कर्मण्येव षष्ठी प्राप्ता भवति। किन्तु वार्तिकेन निषेधात् यदा वार्तिकेन नियमस्य निषेधः क्रियते तदा कर्मणि तदा उभयत्र षष्ठी एवंच रुद्रस्य जगतः भेदिका विभित्सा इति वाक्यप्रयोगः भवति।
अग्रिमं वार्तिकमस्ति शेषे विभाषा। भवन्तः जानन्ति यद् शेष इत्यनेन उक्तादन्यः शेषः। तो इदानीं किम् उक्तं? तो इदानीम् उक्तं यद् अककारयोः नायं विषयः इति। अककारयोः नायं विषयः। अतः स्त्री प्रत्यय विषयकः एव नियमः स्वीक्रियते। अतएव उक्तं स्त्री प्रत्यय इत्येके। अर्थात यत्र स्त्रीत्वरूपार्थबोधकः प्रत्ययः विद्यते स च प्रत्ययः यस्मात् प्रातिपदिकात् जातः तस्मिन् प्रातिपदिके या च धातुः तद् यश्च धातुः तद्धात्वर्थ क्रिया निरूपितं यद् कर्तृत्वं कर्मत्वं तत्र षष्ठी विकल्पेन भवति विभाषा इति। अर्थात विकल्पेन भवति। यथा हरेः जगतः कृतिः। हरेः जगतः कृतिः। अत्र कृधातोः यदा क्तिन् प्रत्ययः तदा कृतिः इति शब्दः निष्पद्यते। क्तिन् प्रत्ययान्त कृतिशब्दस्य क्तिन् प्रत्ययान्तत्वात् स्त्रीलिंगः स्त्रीत्व विशिष्ट रूपार्थबोधकः। स्त्रीत्व विशिष्ट रूपार्थबोधकः यद्यपि प्रत्ययः नास्ति। यत्र प्रत्ययस्तु उक्तिन् प्रत्ययः विद्यते किन्तु उक्तिन् प्रत्यान्त निष्पन्नानां प्रातिपदिकानां स्त्रीलिंगे एव प्रयोगः भवति। या उक्तिन् प्रत्यान्त निष्पन्नानि यानि प्रातिपदिकानि सन्ति तेषां प्रातिपदिकानां प्रयोगः या तेन प्रातिपदिकेन स्त्रीत्व विशिष्ट रूपार्थ बोधः जायते। अतः अत्र क्रीधातोः क्रियानिरूपितं कर्मत्वं विद्यते जगत्पदे, क्रीधातोः क्रियानिरूपितं कर्मत्वं विद्यते हरिपदे। एवञ्च विकल्पेन अत्र कर्तरि कर्मणि षष्ठी। तो यदा कर्तरि विकल्पेन षष्ठी क्रियते तदा एकदा हरेः जगतः कृतिः अथ च विकल्पानन्तरं हरिणा जगतः कृतिः। यतोहि जगत् प्रति हरिः कारणत्वं विद्यते। तो यदा जगत् प्रति हरिः कारणत्वं तो यदा षष्ठी न भवति तदा कारणत्वात् अत्र हेतु इत्यनेन सूत्रेण तृतीया जायते। तत्र विचित्रा इति पदं यद् दत्तं तद् वाक्ये मात्र वैलक्षण्याय बोधयितुमेव प्रयुक्तः विचित्र शब्दः। अस्य षष्ठी उपपत्तौ काचित् भूमिका नास्ति। केचित् अविशेषेण विभाषाम्